ವೀಕ್ಷಕರಿಗೆ ನಮಸ್ಕಾರ ನಮ್ಮ ಚಾನಲ್ಗೆ ಸ್ವಾಗತ ಈಗ ಶಿವಾಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿಯನ್ನು ಪ್ರಾರಂಭಿಸೋಣ ಓಂ ಶಿವಾಯ ನಮಃ ಓಂ ಮಹೇಶ್ವರಾಯ ನಮಃ ಓಂ ಶಂಭವೇ ನಮಃ ಓಂ ಪಿನಾಕಿ ನೇ ನಮಃ ಓಂ ಶಶಿಶೇಖರಾಯ ನಮಃ ಓಂ ವಾಮದೇವಾಯ ನಮಃ ಓಂ ವಿರೂಪಾಕ್ಷಾಯ ನಮಃ ಓಂ ಕಪರ್ದಿನೇ ನಮಃ ओम नीललोहिताय नम ओं शंकराय नम ओं शूलपाणय नम ओं खट्वांगिने नम ओं विष्णुवल्लभाय नम ओं शिपीविष्टाय नम ओं अंबिकानाथा नम ओं श्रीकंठाय नम ओं भक्तवत्सलाय नम ओं भवाय नम ओं शर्वाय नम ओं त्रिलोके ओम श्रीतिक नमः ओम शिवप्रियाय नमः ओम उग्रा नमः ओम कपालिने नमः ओम कामारये नमः ओम ओं अंधकासुरसूदनाय ओम ओं गंगाधराय नमः ओम ललाटाक्षा नमः ओम कालकालाय नमः ओम कृपानिधये नमः ओम भीमा नमः ओम परशुहस्ताय नमः ओम मृगपाणये नमः ओम जटाधराय नमः ओम कैलासवासी नमः ओम कवचिने नम ओं कठोराय नमः ओं त्रिपुरांतकाय ओम ऋषांकाय नमः ओम ऋषभारूढ़ाय नमः ओम ओं विग्रहाय नमः ओम सामप्रियाय नमः ओम स्वरमयाय नमः ओम त्रैमूर्त नमः ॐ अनीश्वराय नमः ॐ सर्वज्ञाय नमः ॐ परमात्मने नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ अविशे नमः ॐ यज्ञमयाय नमः ॐ सोमाय नमः ॐ पंचवक्त्राय पञ्चवक्त्राय नमः ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ओम गणनाथाय नमः ओम प्रजापतये नमः, ओम हिरण्यरेतसे नमः, ओम दुर्दर्शा नमः ओम गिरीशाय नमः ओम गिरीशाय नमः ओम अनघाय नमः ओम भुजंगभूषणाय नमः ओम भर्गाय नमः ओम गिरिदन्वने नमः, ओम गिरिप्रियाय नमः ओम कृत्तिवाससे नमः ॐ पुरारातये नमः ॐ भगवते नमः ॐ प्रमथाधिपतये नमः ॐ मृत्युञ्जयाय नमः ॐ सूक्ष्मतनवे नमः ॐ जगद्व्यापिने नमः ॐ जगद्गुरवे नमः ॐ व्योमकेशाय नमः ॐ महासेनाजनकाय नमः ॐ चारुविक्रमाय नमः ॐ रुद्राय नमः ॐ भूतपतये नमः ॐ स्थाणवे नमः ॐ अहिर्बुज्ञाय नमः ॐ दिगम्बराय नमः ॐ अष्टमूर्तये नमः ॐ अनेकात्मने नमः ॐ सात्मिकाय नमः ॐ शुद्धविग्रहाय नमः ॐ विश्शाश्वताय नमः ॐ कण्डपरशवे नमः ॐ अजाय नमः ॐ पाशविमोचकाय नमः ॐ मृडाय नमः ॐ पशुपतये नमः ॐ देवाय नमः ॐ महादेवाय नमः ॐ अव्ययाय नमः ॐ हरये नमः ॐ पूषदन्तभिदे नमः ॐ अव्यग्राय नमः ॐ दक्षाध्वरहराय नमः ॐ हराय नमः ॐ भगनेत्रभिधे नमः ॐ अव्यक्ताय नमः ॐ सहस्राक्षाय नमः ॐ सहस्रपदे नमः ॐ अपवर्गप्रदाय नमः ॐ अनन्ताय नमः ॐ तारकाय नमः ॐ परमेश्वराय नमः इति श्रीशिवाष्टोत्तरशतनामावलिसम्पूर्णम्